साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। ओम भूर्भुवः गुरुवे नमः। प्रार्थना पूर्वक नमस्कारान् समर्पयामि। गन्धाक्षतपुष्पं समर्पयामि। આજના સ્વસ્તિનેન્દ્રો વૃદ્ધશ્રવાહ ત્રીજા દિવસના મુખ્ય યજમાન શ્રી પ્રકાશભાઈ અને ભારતીબેન બોજાણી અને બોજાણી પરિવાર તથા આજના ભોજન પ્રસાદીના યજમાન શ્રી સુરેશભાઈ અને બીનાબેન પટેલ પટેલ પરિવાર તેઓ અહીંયા પોથી પૂજન કરે છે। પદવંદન કરું જય જય શ્રી જલારામ। ओम भूर्भुवः प्रार्थना पूर्वक गंधाक्षत पुष्पं समर्पयामि। जलाराममहं वन्दे वीरपुर निवासिनीं यस्य कृपा प्रसादेन पूर्णा सन्ति मनोरथा। गुरु ब्रह्मा गुरु विष्णु गुरुर्देवो महेश्वर गुरु साक्षात् परः ब्रह्म तस्मै श्री गुरुवे नमः। ओम भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्पृष्टवाग्निस्वस्तनु दीर्घसेमहि देवहितं जदायुः। वेदकं सर्वं जगुतं जगभाव्यं उतामृतप्रशेषानु चतन्नेन तिरोहति। एतावानस्य महिमा तु ज्यायाश्च पूरुकः पादौ विश्वाभूतानि त्रिपादस्यामृतं देहि। त्रिपादोर्गौदैपुरुषः पादौ श्रीः भवत्पुनः ततो विश्वं विक्रान्त शासनानसनेऽभि। बोलो जलाराम बापा की वीरबाई मात की जय, चंद्र भगवान की जय। सर्व हरिभक्तों ने जय श्री कृष्ण, जय जलाराम। जलाराम कथानो आज त्रीजो दिवस।